नवनवतितमं दशकम् विष्णोर्वीराणि को वा कथयतु धरणेः कश्च रेणोन्निमित्ते यस्यैवाङ्घ्रित्रयेण त्रिजगदभिमितम् मोदते पूर्णसम्पत् योऽसौ विश्वानि धत्ते प्रियमिह परमं धाम तस्याभिया त्वद्भक्ता यत्रमाद्यन्त्यमृतरसमरन्दस्य यत्र प्रवाहः आद्याय शेषकर्त्रे प्रतिनिमिष नवीनाय भर्त्रे विभूतेः भक्तात्मा विष्णवे यः प्रदिशति हविरादीनि यज्ञार्चनादौ कृष्णाद्यं जन्म यो वा महदिह महतो वर्णयेत्सोऽयमेव प्रीतः पूर्णो यशोभिस्त्वरितमभिसरेत् प्राप्यमन्ते पदन्ते े स्तोतारः कवीन्द्रास्तमिह खलु यथा चेतयध्वे तथैव व्यक्तं वेदस्य सारं प्रणुवत जननोपात्तलीलाकथाभिः जानन्तश्चास्य नामान्यखिलसुखकराणीति सङ्कीर्तयध्वम् हे विष्णो कीर्तनाद्यैस्तव खलु महतस्तत्त्वबोधं भजेयम् विष्णोः कर्माणि सम्पश्यत मनसि सदा यै स धर्मा यानीन्द्रस्यैष भृत्यः प्रियसख इव च व्यातनोत्क्षेमकारि ीक्षन्ते योगसिद्धाः परपदमनिशं यस्य सम्यक् प्रकाशं विप्रेन्द्राजागरूकाः कृतबहुनुतयो यच्च निर्भासयन्ते नो जातो जायमानोऽपि च समधिगतस्तुन्महिन्नोऽवसानम् देवश्रेयांसि विद्वान् प्रतिमुहुरपि ते नामशंसामि विष्णो तन्त्वां संस्तौमिनानाविधनुतिवचनैरस्य लोकत्रयस्याप्यूर्ध्वं विभ्राजमाने विरचितवसतिं तत्र वैकुण्ठलोके आपसृष्ट्यादिजन्याः प्रथममयि विभो गर्भदेशे दधुस्त्वा यत्र जीवा जीवाजलशयनहरे सङ्गता ऐक्यमापन् तस्याजस्य प्रभोते विनिहितमभवत्पद्ममेकं हि नाभू दिक्पत्रं यत्किलाहु कनकधरणिभृत्कर्णिकं लोकरूपम् हे लोका विष्णुरेतद्भुवनमजनयत् तन्न जानीथ युष्माकं ह्यन्तरस्थं किमपि तदपरं विद्यते विष्णुरूपं निहारप्रक्षमाया परिवृतमनसो मोहिता नामरूपैः प्राणप्रीत्यैकतृप्ताश्चरथमखपरा हन्तनेच्छा मुकुन्दे मूर्ध्नामक्ष्णाम् पदानां वहसि खलु सहस्राणि सम्पूर्य विश्वम् तत्प्रोत्क्रम्यापि तिष्ठन् परिमितविवरे भासि चित्तान्तरेऽपि भूतं भव्यं च सर्वं परपुरुष भवान् किञ्च देहेन्द्रियादिष्वाविष्टो ुद्गतत्वादमृतसुखरसं चानुभुङ्क्षे त्वमेव यत्तु त्रैलोक्यरूपं दधदपि च ततो निर्गतोऽनन्तशुद्धज्ञानात्मा वर्तसे त्वं तव खलु महिमा सोऽपि तावान् किमन्यत् स्तोकस्ते भागये दृश्यते त्र्यं सकल्पं सान्द्रमोदात्मकमुपरि ततो भाति तस्मै नमस्ते अव्यक्तं ते स्वरूपं दुरधिगमतमं तत्तु शुद्धैकसत्त्वं व्यक्तञ्चाप्येतदेव स्फुटममृतरसाम्भोधिकल्लोलतुल्यं सर्वोत्कृष्टामभीष्टां तदिह गुणरसेनैव चित्तं हरन्तीं मूर्तिं ते संश्रयेऽहं पवनपुरपते पाहि मां कृष्णरोगा श्री i